जय मिथिला। हम टिंकू झा। आइ अहाँ सब एहि बाबा के वीडियो पर देखने हेबनि। 98 साल के उम्र में हिनकर आवाज एखनो जे छनि जे अहाँ एकदम साक्षात सरस्वती छथिन हिनका गला में। एहि बाबा के मंत्र के उच्चारण जे हम देखै छलियै हँ वीडियो में, आइ हमहूँ कहलहुँ एहि बाबा लग जाकऽ पूरा मिथिला, पूरा भारत के कल्याण के लेल, पूरा विश्व कल्याण के लेल बाबासँ हमहूँ नवरात्रा चलै छै तऽ बाबा किछु मंत्र अहाँ सुनबियौ। 98 साल के उम्र छनि एहि बाबा के। बाबा किछु मिथिलावासी भारतवासी के कल्याण लेल कोनो मंत्र एगो सेहो अहाँ बजियौ। साक्षात सरस्वती छथि अहाँके जुबान में। ओम प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणे तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता उक्तानि तानि नामानि ब्रह्मणैव महात्मना अग्नादसमानस्य शत्रुमध्ये गतोरण विखमे दुर्गमे चैव भयाता शरणं गता न ते कां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोक दुःख भयं नै जयसु भक्त्या स्मृता तेषां वृद्धे प्रजायते जे त्वां स्मन्त देवेश रक्षसे तान् संशया प्रेत संसार चामुंडा बाराहे महिगासना ऐन्द्रे गजमारूढ़ा वैष्मे गरुड़ासना माहेश्वरी वृघारूढ़ा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेत रूप धरा देवी ईश्वरे वृखवाहना ब्राह्मणे हंसमारूढ़ा सर्वाभरण भोजिता इत्येता मातरा सर्वा सर्वयोग समन्विता नानाभरण सौभाग्या नानारत्न शोभिता दृश्यन्ते रथमारूढ़ा देव्यः क्रोध समाकुला शङ्खं चक्रं गदां शक्तिं हलं समसलायुधं खैटकं तोमरं चैव परशुं पाशमेव च चिन्तायुधं त्रिशूलं च सारम् आयुधमुत्तमं दैत्यानां देहनाशाय भक्त्यानाम् अभयाय च धारयन्त्यायुधानि च देवानां च हिताय नमस्ते अस्तु महारुद्र महाघोर पराक्रम महाबले महोत्साह महाभय विनाशिने त्राहि मां देवी दुःख प्रेक्षे शत्रूणां वैवर्धने प्राच्यां रक्षतु मामेन्द्र आग्निजामग्निदेवता दक्षिणे यवद्वाराहे नैऋत्यां खर्धारिणे प्रतीच्यां वारुणे रक्षे बाहुभ्यां मृगवाहिने उदीच्यां पादकुमारि ऐशान्यां शूलधारिणे ऊर्ध्वं ब्रह्माणि मे रक्षे तथा वैष्णवी तथा एवं ददिशो रक्षे चामुण्डा सवाना जया मे सागरता पातु विजया पातु प्रेषिता अजिता वाम पारसेतु दक्षिणे च पराजिता शिखामुद्योतनी रक्षे उमा मूर्धनि व्यवस्थिता मालाधरे ललाटे च भ्रौ रक्षे यशस्वनि त्रिनेत्राद्गुरु मध्ये जमघण्टासनासे शङ्खिनी चक्षुषोर्मध्ये श्रोत्रोद्वारवासने कपोलौ कालिका रक्षे कर्मूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षति कुमारी कण्ठदेशे तु चन्द्रिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी युक्तं रक्षे वाचं मे सर्वमङ्गला गिरिभायां भद्रकाली च पृष्ठवंशे धनुर्धरि नीलग्रीवा वैकण्ठे नलिकान्नलकौबरी स्कन्धयो खर्गिनी रक्षे बाहु मे वज्रधारिणे हस्तयोर्दण्डिनी रक्षे अम्बिका चाङ्गुलीगिजा नागा।